दक्षिणं पार्श्वं विश्वेश देवानामुत्तरम् इन्द्राग्न्योः पक्षते सरस्वत्यै पक्षतिर्मित्रस्य तृतीया सोमस्य चतुर्थे निरृत्ये पञ्चम्यग्ने सोमयो षष्ठे सर्पाणाग् सप्तमे विष्णोरष्टमे पोष्णो नवमे त्वष्टर्दशमेन्द्रस्यैकादशी वरुणस्य द्वादशी यम्यै त्रयोदशी यावा पृथिव्योर्दक्षिणं पार्श्वं विश्वेशां देवानामुत्तरम् मरुताग्स्कन्धा विश्वेशां देवानां प्रथमा केकसा रुद्राणां द्वितीया द्वितीयानां तृतीया वायो पुच्छमग्ने सोमयोर्भासदौ क्रौञ्चौ श्रोणिभ्यामिन्द्रा बृहस्पतिः ऊरुभ्यां मित्रावरुणा अलगाभ्यामाक्रमणग् स्थूराभ्यां बलङ्कुष्ठाभ्याम् पोषणं दोर्भ्यामश्विना अग्नसाभ्याग रुद्रग्रोराभ्याम् अग्नेः पक्षतिर्वायोर्निपक्षतिरिन्द्रस्य तृतीया पञ्चतुर्थे आदित्ये पञ्चमेन्द्राण्यै षष्ठे मरुताग् सप्तमे बृहस्पतिरष्टमे पोष्णो नवमे त्वष्टर्दशमेन्द्रस्यैकादशे वरुणस्य द्वादशे यमस्य त्रयोदशे इन्द्राग्न्योः पक्षते सरस्वत्यै निपक्षतिर्मित्रस्य तृतीया सोमस्य चतुर्थे निरृत्ये पञ्चम्यग्ने सोमयो षष्ठे सर्पाणाग् सप्तमे विष्णोरष्टमे पोष्णो नवमे त्वष्टर्दशमेन्द्रस्यैकादशे वरुणस्य द्वादशे यम्यै त्रयोदशे यावा पृथिव्योर्दक्षिणं पार्श्वं विश्वेशा देवानामुत्तरम् मरुताग्स्कन्धा विश्वेशां देवानां प्रथमा केकसा रुद्राणां द्वितीया आदित्यानां तृतीया वायोः पुच्छमग्ने सोमयोर्भासदौ क्रौञ्चौ श्रोणिभ्यामिन्द्रा बृहस्पतिः ऊरुभ्यां मित्रावरुणा अलगाभ्यामाक्रमणग्स्थोराभ्यां बलाङ्कुष्ठाभ्याम् पोषणं वनिष्ठुनान्धाकेन् स्थूलगुदया सर्पान् गुदाभिर्विकृता आन्द्रैरपोभस्तेन वृषणमाण्डाभ्याम् वाजेनग्नशेपेन प्रजाग्नरेतसा चाषान् पित्तेन प्रदरान् वायुना कोष्माञ्छगपिण्डैः इन्द्रस्य क्रोलोदित्ये पाजस्यं दिशान् यत्र वोदित्ये भसत् जीमूतान् हृदयो पशनान्तरिक्षं पुरे ततो नभा उदर्येण चक्रवाको मतस्नाभ्यां दिवं वृक्काभ्याङ्गिरेण प्लाशिभिः उपालान् प्लेन्हावल्मेकान् क्लोमभिर्ग्लौभिर्गुल्मान्
हिराभिस्रवन्ते हृदान् कुक्षिभ्याज्ञसमुद्रमुदरेण वैश्वानरं भस्मना विधृतिर्नाभ्याघृतज्ञरसेनापो योष्णामरेचेर्विट्पट्भर्निहार मोष्मणाशीनं वसया प्रोष्वा अश्रुभिः राधुनेर्दोषिकाभिरस्नारक्षाज्ञसि चित्राण्यङ्गैर्नक्षत्राणि रूपेण पृथिवी त्वचाजुम्बकाय स्वाहा हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदा धारपृथिवीन्द्यामुते मां कस्मै देवाय हविषा विद्धेमा यः प्राणतो निमिषतो महित्वैक यद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विद्धेमा यस्य हिमवन्तो महित्वा यस्य समुद्रज्ञरसया सहाहुः यस्य माः प्रदिशो यस्य बाहु कस्मै देवाय हविषा विद्धेमा य आत्मदा बलदा यस्य विश्व उपासते प्रशिषं यस्य देवाः यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विद्धेमा अनो भद्राः क्रतवो यन्तो विश्वतो दब्धासो अपारेतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिव्ये देवानां भद्रासो मतर्जुयतान् देवानाग्ने रातिरभिनो निवर्तताम् देवानाग्ने सख्यमुपासेदिमा वयं देवानायुः प्रतिरन्तो जीवसे तान् पूर्वयान् विदाहोमहे वयं भगं मित्रमदितिन्दक्षमश्रद्धम् अर्यमणं वरुणज्ञ सोममश्विना सरस्वतेन स्वभगामयस्करत् तन्नो वातो मयो भुवातो भेषजन्दन्माता पृथिवे तत्पिताद्योः तद्ग्रावाणस्वामसुतो मयो भुवस्तदश्विना शृणुतं धिष्ण्या युवम् तमीशानं जगतस्तस्थोषस्पतिं धियं जिन्वमवसे होमये वयम् पूषणो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये स्वस्ति न इन्द्रो वृद्धश्रावा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पृषदश्वा मरुतः पृश्ने मातरश्वभञ्यवनो विदधेषु जग्मायः अग्निजिह्वा मनवः सूरचक्षसो
विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्सस्तनोभिर्व्याशेम देवहितं यदायुः शतमिन्नु शरदो अन्ते देवा यत्रानश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारेर्षतायुर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वाम् मानो मित्रो वरुणो अर्यमायुरिन्द्ररिभुक्षा मरुतः परीक्षन् यद्वाजिनो देवजातस्य सप्तेः प्रवक्ष्यामो मिदथे वीर्याणि यन्निर्निजारेक्ष्णसा प्रावृतस्य रात्यङ्ग्रभीतां मोक्षतो नयन्ति सुप्राङ्गजो मेम्यद्विश्वरूप इन्द्र पूष्णो प्रियमप्येति पाथः येषच्छागः पुरो अश्वेन वाजिना पूष्णो भागो नीयते विश्वदेव्यः अभिप्रियं यत्पूरोळाशमर्वतात्पष्टे देनग् सौश्रवसाय जिन्वते यद्धविष्यमृतशो देवयानन्तर्मानुषाः पर्यश्वन्नयन्ते अत्रापोष्णः प्रथमो भागयेति यज्ञं देवेभ्यः प्रतिवेदयन्नजः होताध्वर्युरावय अग्निमिन्धोऽग्रावग्राभ उतशग्रस्तासु विप्रः तेन यज्ञेन स्वरङ्कृतेन स्विष्टेन पक्षाणा आपृणध्वाम् योपौरस्का उत ये योपवाहाश्च शालै ये अश्वयोपायतक्षते ये चार्वाते पचनग्सम्भरन्त्युतो तेषामभिगोर्तिर्न इन्वतो उपप्रागात् सुमन्मेधायि मन्मा देवनामाशा उपवीतपृष्ठः अन्वेनं विप्रार्षयो मदन्ते देवानां पुष्टे च कृमा स्वबध्वम् यद्वाजिनो दामा सन्दानमर्वतो यासेर्षण्या रशनारज्जोरस्य यद्वाघास्य प्रभृतमास्य तृणज्ञ सर्वाताते अपि देवेष्वस्तु यदश्वस्य क्रविशो मक्षिकाशयद्वा स्वरौ स्वधितौ रिप्तमस्ति यद्धस्तयोषमित्वर्यन्नखेषु सर्वाताते अपि देवेष्वस्तु यदोवध्यमुदरस्यापवाति य अमस्य क्रविशो गन्धो अस्ति सुकृता तच्छामितारः कृण्वन्तु तमेधग् श्रुतपाकं पचन्तु
यत्ते गात्रादग्निना पच्यमान दभिषोलन्निहतस्यावधावते मातद्भूम्यामाश्रेषन्मातृणेषु देवेभ्यस्तदुषद्भ्यो रातमस्तु ये वाजिनं परिपश्यन्ति पक्वञ्यये माहु सूरभिर्निर्हरति ये चार्वतोमाग्सभिक्षामुपासत उतो तेषामभिगोर्तिर्न इन्वतो यन्नेक्षणम् आगस्पचन्या उखाया पात्राणि योष्ण आसेचनानि ओष्मन्या पिधाना चरोणामङ्कासुना परिभूषन्त्यश्वम् मा त्वाग्न्यध्वनये धूमगन्धर्मोघा भ्राजन्त्यभिविक्तजघ्रेः इष्टं वेदमभिगोर्तं वषट्कृतं तं देवासः प्रति गृह्णन्त्यश्वम् निक्रमणं निषदनं विवर्तनं यच्च पड्वेषमर्वतः यच्च पपो यच्च घासिञ्जघास सर्वाता ते अपि देवेष्वस्तु यदश्वायवास उपस्तृणन्त्यधिवासंय हिरण्यान्यस्मै सन्दनमर्वन्तं पड्वेषं प्रिया देवेष्वायमयन्ते इमानुकं भुवनाशेषधामेन्द्रश्च विश्वे च देवाः आदित्यैरिन्द्रः सगनो मरुद्भिरस्मभ्यं भेषजाकारत् यज्ञं च नस्तन्वं च प्रजां च आदित्यैरिन्द्र सहसेषधाति अग्ने त्वन्नो अन्तम उतत्राता शिवो भववरोध्यः वसोरग्निर्वसोश्रवा अच्छा नक्षिद्युमत्तामग्रयिन्दाः तन्त्वा शोचिष्ठदे दिवसुम्नाय नूनमीमहे सखिभ्योः परस्तात् अर्वाचीं मनुष्याः ऊर्जम् उपेति जीवन्ति क्रूरम् इव वै एतत् करोति यत् खनति अपः अवेति नयति शान्त्यै यवमतिरिति यवमतिः अवेति नयति ऊर्क् वै यवः ऊर्क् उदुम्बरः ऊर्जा एव ऊर्जं समिति अर्धयति यजमानेन सम्मितेति सम्मिता औदुम्बरी भवति यावान् एव यजमानः तावतीम् एव अस्मिन् ऊर्जं दधाति पितॄणां सदनम् असि इति बर्हिः अवेति स्तृणाति पितृदेवत्यमिति पितृदेवत्यम् हि एतत् यत् निखातमिति निखातं यत् बर्हिः अनवस्थीर्येत्यनवस्थीर्यमिनुयात् पितृदेवत्येति पितृदेवत्य अनिखातेति निखाता स्यात् बर्हिः अवस्थीर्येत्यवस्थीर्यमिनोति अस्याम् एव एनां मिनोति अथो इति स्वारुहमिति स्वारुहम् एव एनां करोति उदिति दिवं स्तभान एति अन्तरिक्षं प्रण इति आह येषां लोकानां विधृत्या इति विधृत्यै द्युतानः त्वा मारुतः मिनोतु इति आह द्युतानः स्म वै मारुतः देवानाम् औदुम्बरीं मिनोति तेन एव एनां मिनोति ब्रह्मवनिमिति ब्रह्मवनिं त्वा क्षत्रवनिमिति क्षत्रावनिम् इति आह यथा यजुरिति यथा यजुः एव एतत् घृतेन
द्यावा पृथिवी इति द्यावा पृथिवी एति प्रणेथाम् इति औदुम्बर्यां जुहोति द्यावा पृथिवी इति द्यावा पृथिवी एवारसेन अनक्ति आन्तमित्या अन्तम् अन्ववस्रावयतीत्यनो अवस्रावयति आन्तमित्या अन्तम् एव यजमानं तेजसा अनक्ति ऐन्द्रम् असि इति छदिः अधिनीति दधाति ऐन्द्रम् हि देवतया सदः विश्वजनस्येति विश्वजनस्य छाया इति आह विश्वजनस्येति विश्वजनस्य हि एषा छाया यत् सदः नवछदीति नवछदी तेजस्कामस्येति तेजः कामस्य मिनुयात् त्रिवृतेति त्रिवृता स्तोमेन संमिता इति संमितमिति संमितं तेजः त्रिवृतिति त्रिवृत् तेजस्वी एव भवति एकादश छदीत्येकादश छदि इन्द्रियकामस्येति इन्द्रियकामस्य एकादशाक्षरेत्येकादश अक्षर त्रिष्टुक् इन्द्रियं त्रिष्टुक् इन्द्रियावी एव भवति पंचदश छदीति पंचदश छदि भ्रातृव्यवत इति भ्रातृव्यावतः पंचदश इति पंचादशः वज्रः भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै सप्तदश छदीति सप्तदश छदि प्रतिष्ठाकामस्येति प्रतिष्ठा प्रजाकामस्येति प्रजाकामस्य सप्तदश इति सप्तादशः प्रजापतिरिति प्रजापतिः प्रजापतेरिति प्रजापतेः आप्त्यै एकविंशति छदीत्येकविंशति छदि प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य एकविंश इत्येकविंशः स्तोमानां प्रतिष्ठेति प्रतिष्ठा प्रतिष्ठित्या इति प्रतिष्ठित्यै उदरं वै सदः ऊर्क उदुम्बरः मध्यतः औदुम्बरी मिनोति मध्यतः एव प्रजानामिति प्राजानाम् ऊर्जं दधाति तस्मात् मध्यतः ऊर्जा भुञ्जते यजमानलोक इति यजमानलोके वै दक्षिणानि छदीगुंषि भ्रातृव्यलोक इति भ्रातृव्यलोके उत्तराणीत्युत्तराणि दक्षिणानि उत्तराणीत्युत्तराणि करोति यजमानम् एव अयजमानात् उत्तरमित्युत्तरं करोति तस्मात् यजमानः अयजमानात् उत्तर इत्युत्तरः अन्तर्वर्तानित्यन्तः वर्तान् करोति व्यावृत्या इति व्यावृत्यै तस्मात् अरण्यं प्रजा इति प्राजाः उपेति जीवन्ति परीति त्वा गिर्वणः गिरः इति आह यथा यजुरिति यथा यजुः एव एतत् इन्द्रस्य स्युः असि इन्द्रस्य ध्रुवम् असि इति आह ऐन्द्रं हि देवतया सदहायं प्रथमं ग्रन्थिं ग्रथ्नीयात् यत् तं न विस्रगं सजेदिति विस्रगं सजेत् अमेहेन अध्वर्युः प्रेति मीयेत तस्मात् सः विस्रस्य इति विस्रस्यः शिरः वै एतत् यज्ञस्य यत् हविर्धानमिति हविः धानम् प्राणा इति प्राणाः उपरवा इत्युपरवाः हविर्धान इति हविः धाने खायन्ते तस्मात् शीर्षन् प्राणा इति प्राणाः अधस्तात् खायन्ते तस्मात् अधस्तात् शीर्ष्णः प्राणा इति प्राणाः रक्षोहन इति रक्षहाहनः बलगहन इति बलगाहनः वैष्णवान् खनामि इति आह वैष्णवाः हि देवतया उपरवा इत्युपरवाः असुराः वै निर्यन्त इति निहीयन्तः देवानां प्राणेष्विति प्राणेषु बलगानिति बलगान् नीति अघनन् तान् बाहुमात्र इति बाहुमात्रे अन्विति अविन्दन् तस्मात् बाहुमात्रा इति बाहुमात्राः खायन्ते इदम् अहं तं बलगमिति बलागम् उदिति वपामि यं नः समानः यम् असमानः निचखानेति नीचखाना इति आह
द्वौ वा पुरुषौ यः च एव समानः यः च असमानः यम् एव अस्मै तौ बलगमिति बलागं निखनत इति निखनतः तम् एव उदिति वपति समिति तृणत्ति तस्मात् सन्तृण्णा इति संतृण्णाः अन्तरतः प्राणा इति प्राणाः न समिति भिन्नत्ति तस्मात् असंभिन्ना इत्यसंभिन्नाः प्राणा इति प्राणाः अपः अवेति नयति तस्मात् आर्द्राः अन्तरतः प्राणा इति प्राणाः यवमतिरिति यवमतिः अवेति नयति ऊर्क वै यवः प्राणा इति प्राणाः उपरव इत्युपरवाः प्राणेष्विति प्राणेषु एव ऊर्जं दधाति बर्हिः अवेति स्तृणाति तस्मात् लोमशाः अन्तरतः प्राणा इति प्राणाः आज्येन व्याघारयतीति व्याघारयति तेजः वै आज्यं प्राणा इति प्राणाः उपरव इत्युपरवाः प्राणेष्विति प्राणेषु एव तेजः दधाति हनु इति वै एते इति यज्ञस्य यत् अधिशवने इत्यधिशवने न समिति तृणत्ति असन्तृण्णे इत्यसंतृण्णे एहि हनु इति अथो इति खलु दीर्घसोम इति दीर्घसोमे सन्तृज्ये इति सन्तृज्ये धृत्ये शिरः वै एतत् यज्ञस्य यत् हविर्धानमिति हविः धानम् ओम संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोपसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
సూసకము బాసికము ఊపచన్ను గొప్పలివి భోజగుండలు చూపులు చూపులు మీకు సూసకము బాసికము ఊపచన్ను గొప్పలివి భోజగుండలు తీపుల మోవి తేనెలు తీరని మధుపర్కములు తీపుల మోవి తేనెలు తీరని మధుపర్కములు దాపుగ పెండ్లి ఆడరయ్యా తగుదగు మీకును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదెనేము లక్ష్మీనారాయణులే లలనయు నీవును లక్ష్మీ కళ్యాణము లీలతో పాడెదమిదెనేము పాడెదమిదెనేము మాటలు మీకిద్దరికి మదన మంత్రములు యధి సవనే జిహ్వా చర్మ గ్రావాణః దంతా ఆహ ముఖం ఆహవనీయ ఇత్యా ఆహవనీయః నాసికా ఉత్తరవేదిరిత్యుత్తరవేదిః ఉదరం సదః యదా ఖలు వై జిహ్వయా దత్స్వితి దత్ సు అధీతి ఖాదతి అథ ముఖం గచ్చతి యదా ముఖం గచ్చతి అథ ఉదరం గచ్చతి తస్మాత్ హవిర్ధాన ఇతి హవిః ధానే చర్మణ్ అధీతి గ్రావభిరితి గ్రావభిః అభిషుత్యేత్యభిసుత్య ఆహవనీయ ఇత్యా ఆహవనీయే భూత్వా ప్రత్యంచః పరేత్యేతి పరా ఇత్యా సదసి భక్షయంతి యః వై విరాజ ఇతి వీరాజః యజ్ఞముఖ ఇతి యజ్ఞముఖే దోహం వేద దుహే ఏవ ఏనాం ఇయం వై విరాడితి విరాట్ తస్యై త్వక్ చర్మ ఊధః అధిశవనే ఇత్యధి సవనే స్తనా ఆహ ఉపరవా ఇత్యుపరవాః గ్రావాణః వత్సాః ఋత్విజः దుహन्ति సోమः పయः యः ఏవం వేద దుహే ఏవ ఏనాం చాత్వాలాత్ ధిష్ణియాన్ ఉపేతి వపతి యోనిః వై యజ్ఞస్య చాత్వాలం యజ్ఞస్య సయోనిత్వాయేతి సయోనిత్వాయ దేవాః వై యజ్ఞం పరేతి అజయంత తం ఆగ్ని ఇధ్రాదిత్యాగ్ని ఇధ్రాత్ పునః అపేతి అజయన్ ఏతత్ వై యజ్ఞస్య అపరాజితమిత్యపరాజితం యత్ ఆగ్ని ఇధ్రమిత్యాగ్ని ఇధ్రం యత్ ఆగ్ని ఇధ్రాదిత్యాగ్ని ఇధ్రాత్ ధిష్ణియాన్ విహరతీతి విహరతి యత్ ఏవ యజ్ఞస్య అపరాజితమిత్యపరాజితం తతః ఏవ ఏనం పునః తనుతే పరాజిత్యేతి పరాజిత్య ఇవ ఖలు వై ఏతే యంతి ఏ బహిష్పవమానమితి బహిః పవమానం సర్పంతి బహిష్పవమాన ఇతి బహిః పవమానే స్తుతే ఆహ అగ్నిదిత్యగ్ని ఇత్ అగ్నీన్ వీతి హర బరిః స్తృణాహి పురోడాశాన్ అలం కురు ఇతి యజ్ఞం ఏవ అపజిత్యేత్యపజిత్య పునః తన్వానాః యంతి అంగారైః ద్వే ఇతి సవనే ఇతి వీతి హరతి శలాకాభిః తృతీయం సశుక్రత్వాయేతి సశుక్రత్వాయేతి సశుక్రత్వాయ అథో ఇతి సమితి భరతి ఏవ ఏనత్ ధిష్ణియాః వై అముష్మిన్ లోకే సోమం అరక్షన్ తేభ్యః అధీతి సోమం ఏతి అహరన్ తం అన్వవాయన్నిత్యనో అవాయన్ తం పరీతి అవిశన్ యః ఏవం వేద విందతే పరివేష్టారమితి పరివేష్టారం తే సోమపీఠేనేతి సోమపీఠేన వీతి ఆర్ధ్యంత ते देवेषु सोमपीठमिति सोमपीठम् ऐच्छन्त समिधः सप्त जिह्वा सप्तर्षयः सप्तधाम प्रियाणि
सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो नीरापृणस्व घृतेन इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे वसोर्धारा अंजुहोति वसोर्मेधारा सदिति वा एषा हूयते घृतस्य वा एनमेषा धारामुष्मिन् लोके पिन्वमानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यन्ते जो वसोर्धारा तेजसैवास्मै तेजो वरुन्धेऽथो कामा वै वसोर्धारा कामानेवावरुन्धे
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।